समधावते। स्वाहा। ऐश्वरी त्रिमूलेन तथा शक्तेन वैष्णवी नित्या जगण कौमारी तथा शक्त्या विगोपिनः। स्वाहा। इन्द्रीकुलिशपातेन शंशोदित्यदानव हेतु विदारिता दिव्यं रुधिरो प्रवर्षिणा। स्वाहा। कुण्डहारा वीसदा दृष्टाग्रवक्षसा बालमूर्तया निपदश्चक्रेण सा विदारिता। स्वाहा। विदारिता चन्यान् भक्ष्यन्ति महासुरान् नारसिंहे तथा राज्यो नादा पूरित दिगम्बरा। स्वाहा। हटा शीर्षुरा शिवदूत्य विघोषिता हेतुर्पृथिव्या पतितास्ताश्चाघातसाधना। स्वाहा। मातृगणं क्रुद्धं मर्दयन्तं महासुरान् दृष्ट्वा व्योपायैर्विधेर्नेषु देवादिसेनिका। स्वाहा। रायन् प्रान् दृष्ट्वा दिव्यान् मातृगणार्पितान् युध्यमानयो क्रोधो रक्तबीजो महासुरा। स्वाहा। रक्तबिन्दुर्यदा गोमो पादयस्य शरीरता उत्पतिः वेदिन्यान् प्राणं सत्तासुरा। स्वाहा। युयुज्ये च गदापाणि इन्द्रशक्त्या महासुरा तश्चेन्द्रे स वज्रेण रक्तबीजमतण्ड्यत। स्वाहा। पुरुषेणात्याशो भावस्तावशोणितं तमस्तदास्तो योदाद्रोपात् पराक्रमा। स्वाहा। या भरता पतिता यस्य शीलाग्रवक्तिविन्दवा तावत्ता पुरुषा जाता सतवीर्यबलविक्रमा। स्वाहा। एषामे यदुमो तत्र पुरुषारक्तसम्भव सम्मातृभिरयुग्र शस्त्रसहस्रपातीति भीषण। स्वाहा। वज्रपातेन हिमस्य शिरोजदा बालहरक्त पुरुषा सन्तो जाता सहस्रशा। स्वाहा। वैष्णवी सम्प्रेतेन चक्रेण विजगानः गदया ताण्डयामास इन्द्रीतं सुरेश्वरम्। स्वाहा। वैष्णवी चक्रविनस्य रुधिस्रावसम्भवे सहस्राशो जगदव्याप्तं तत्प्रमाणैर्महासुरे। स्वाहा। जगान् कौमारी वाराही तथासिना ईश्वरी त्रिशूलेन रक्तबीजं महासुरम्। स्वाहा। सा चापि गत्यादित्या सर्वा एवाहनत्पृथ मातृकोपसमाविष्टो रक्तबीजो महासुरा। स्वाहा। स्वाहा। सुरा सिंह सम्भूतेर्सुरे सकलं जगत् व्याप्तमासि ततो देवाभ्यमाजमुत्तमं। स्वाहा। तान् विषाणं सुराणं दृष्ट्वा चण्डिका प्रावत्सर उवाच काली चामुण्डे स्थिरवदनकुरु। स्वाहा। पादसम्भूतान् रक्तबिन्दु महासुरान् रक्तबिन्दो प्रकीर्त्या त्वं भद्रे नानेन वेगिना। स्वाहा। चरणे समुत्पन्ना महासुरान् एवमेष भयं दैत्याक्षिण रक्तो गमिष्यति। रक्ष्यमाणास्तु योग्रा सा चोत्पत्त्यान्तिका परे इति उक्त्वा माततो देवी शूलेनापि जगानतां। स्वाहा। मुखेन कादियज्ञे रक्तबीजस्य शोणितां ततो सा जगानाचण्डिकां। स्वाहा। नाचास्य वेदना चक्रे गता पातो यन्तामपि तस्यास्य देवासु भक्तावशोणितं। स्वाहा। तस्य वक्त्रेण चामुण्डा संप्रतिष्ठति मुखे समुद्रकापेयस्य रक्तपापन्महासुरा। स्वाहा। तस्वा चामुण्डा पापो तस्य शोणितां देवी शूलेन वज्रेण पाणैरसेभिरभिष्टिभिः। स्वाहा। जगान रक्तबीजोतं चामुण्डा स्थापपात्महि पृष्ठे साधुसङ्गसमाहता। स्वाहा। वीरसत्त्वमहिपाद रक्तबीजो महासुरा स्वाहा। एषामात्रिगणो जातो नागसागरबलोदता। ॐ स्वाहा। घी की आहुतियां करेंगे तीन। ओम अम्बे स्वाहा। ओम अम्बे की स्वाहा। ओम अम्बाई की नमः। स्वाहा। जल किशोरी। ओम जय जय मार्कंडे पुराणे सावर्णिके मन्वन्तरे देवी महात्मा सत्या सन्तो मम जय मानस कामा श्री जगदम्बार्पणमस्तु। बोलिए सच्चे दरबार की। फिर आहुति करें, अपने कुलदेव को प्रणाम करें। ओम कुलानां शुभदा शान्ता सर्वदा सर्ववर्धना आयुर्बलं यशो देहि देवाय नमस्तुते। आहुति करेंगे। ओम सर्वे कुलदेवाय स्वाहा। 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 गुरु मंत्र। से आहुति करें। ओम श्री गुरुवे स्वाहा। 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 जल छोड़ दें। अनेन होमेन कुलदेवताः गुरुदेवाः प्रीयतां नमः। फिर आहुति करें। ओम राम रामाय स्वाहा। ओम राम रामाय स्वाहा। ओम राम रामाय स्वाहा। ओम हंग हनुमते स्वाहा। ओम हंग हनुमते स्वाहा। ओम हंग हनुमते स्वाहा। ओम हंग हनुमते स्वाहा। ओम ऐं अन्नपूर्णाय स्वाहा। ओम भगवते रुद्राय स्वाहा। ओम भगवते रुद्राय स्वाहा। ओम भगवते रुद्राय स्वाहा। ओम भगवते जगदम्बायै स्वाहा। ओम भगवते महालक्ष्म्यै स्वाहा। ओम नारायणाय स्वाहा। ओम ग्रामदेवताय स्वाहा। ओम स्थानदेवताय स्वाहा। ओम सर्वेभ्यो देवेभ्यो स्वाहा। जल छोड़ दें। अनेन होमेन दीयतां नमः। घी की आहुति करें। ॐ भूः स्वाहा। ॐ भव स्वाहा। ॐ स्वः स्वाहा। ॐ भूर्भुवः स्वाहा। ॐ प्रजापतये स्वाहा। ॐ अग्नि स्वस्तिकृते स्वाहा। जल के छोड़ें। अनेन होमेन प्रीयतां नमः। बोलिए यज्ञ भगवान की जय, सच्चे दरबार की जय। चलें, अपना अपना आसन वंदना करें, अपने अपने आसन के ऊपर आ जाएं। भगवती की पवित्र आरती करेंगे। ध्रुवद है इधर, संजू भी है। जो लोग आगे पीछे बैठे हैं, पंडाल में बैठे हैं, लाइए। यज्ञ भगवान के पश्चिम द्वार में आ जाएं। ਇੱਥੇ ਖੜੋ ਯਾਰ, ਆਰਤੀ ਕਰਾ ਲਓ। ਇੱਥੇ ਖੜੋ ਦਰਵਾਜ਼ੇ। अपनी अपनी धूप ज्योति दे रहे, खड़े हो जाएं अपने अपने आसन के ऊपर। भगवती की पवित्र आरती करेंगे। आराम आराम। ॐ ज्वालामालिन्यै नमः, रत्नेश्वर्यै नमः। गन्धाद्योपचारैः पूजनं समर्पयामि, गन्धापुष्पाणि समर्पयामि, नैवेद्यं निवेदयामि, प्रार्थयामि। हरिः ॐ मायिदगुं हरिः प्रयाणनं मे असुरशरीरगुं सर्वगणगुं स्वसरे आत्मसनि प्रजासनि भजुसनि लोकसन्न भयसनि अग्निः प्रयं बहुलाति करोत्पन्नं वयोरेतो अस्मासु दत्त। ॐ जय अम्बे गौरी मैया, जय श्यामा गौरी, तुमको निश दिन ध्यावत मैया जी को निश दिन ध्यावत हरि ब्रह्मा शिव हरि। ॐ जय अम्बे गौरी। मांग सिंदूर विराजत को मृग मद को मैया। माला रक्त पुष्प गल माला कंठन पर साजी ओम जय अम्बे गौरी। हरि वाहन राजत खड़ग खपरदारी मैया खड़ग खपरदारी। सुर नर मुनि जन सेवक सुर नर मुनि जन सेवक तिनके दुख हारी ओम जय अम्बे गौरी। कानन कुंडल शोभित नासा मोती मैया नासा मोती। कोटिक चंद्र दिवाकर कोटिक चंद्र दिवाकर समराजत ज्योति ओम जय अम्बे गौरी। शुंभ निशुंभ विदारे महिषासुर राती मैया महिषासुर राती। धूम्र विलोचन नैना धूम्र विलोचन नैना निश दिन मदमाती ओम जय अम्बे गौरी। चंड मुंड संहारे शोणित बीज हरे मैया शोणित बीज हरे। मधु कैटभ दौ मारे मधु कैटभ दौ मारे सुरवर हीन करे ओम जय अम्बे गौरी। ब्रह्माणि रुद्राणि तुम कमला रानी मैया तुम कमला रानी। आगम निगम बखानी आगम निगम बखानी तुम शिव पटरानी ओम जय अम्बे गौरी। 64 जोगिनी गावत नृत्य करत भैरो मैया नृत्य करत भैरो। बाजत ताल मृदंगा बाजत ताल मृदंगा और बाजत डमरू ओम जय अम्बे गौरी। तुम ही जग की माता तुम ही हो भरता मैया तुम ही हो भरता। भक्तन की दुख हरता भक्तन की दुख हरता सुख सम्मति करता ओम जय अम्बे गौरी। पूजा आठ अति शोभित बर मुद्राधारी मैया बर मुद्राधारी। मन वांछित फल पावत मन वांछित फल पावत सेवत नर नारी ओम जय अम्बे गौरी। कंचन थाल विराजत अगर कपूर बाती मैया अगर कपूर बाती। श्रीमाल के तुम्हें राजत माल के तुम्हें राजत कोटि रतन ज्योति ओम जय अम्बे गौरी। अम्बे जी की आरती जो कोई नर गावे मैया जो कोई नित गावे। कहत शिवानंद स्वामी कहत हरि हर स्वामी मन वांछित फल पावे ओम जय अम्बे गौरी। जय श्यामा गौरी जय मंद। त्वमेव बन्धो च सखा त्वमेव त्वमेव विद्या च द्रविणं त्वमेव त्वमेव सर्वं मम देव देव। ॐ भगवती महाकाली महालक्ष्मी महासरस्वत्यै नमः। आरार्तिक्यं समर्पयामि। जलेन शीतलीकरणं देवादिवन्दनम् आत्मादिवन्दनम् हस्तो प्रक्षालय। अपने अपने हाथ धोएं, दोनों हाथों में फूल लें, पुष्पांजलि करें। हरिः ॐ मानिनेन यज्ञमयन्त देवासानि धर्माणि प्रथमान्यासन्न देहनागं महिमाना सचन्त यत्र पूर्वे साध्याः सन्ति देवाः। ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। ॐ शुभकाये च विद्महे कमलमाला च धीमहि तन्नो गौरी प्रचोदयात्। ॐ कात्यायनी च विद्महे कन्याकुमारी च धीमहि तन्नो गौरी प्रचोदयात्। ॐ साङ्गाभ्यां सपरिवाराभ्यां सयुधाभ्यां सशक्तिकाभ्यां सवाहनाभ्यां भगवती महाकाली महालक्ष्मी महासरस्वती नमः। मंत्र पुष्पांजलि समर्पयामि। ॐ गतं दुःखं गतं पापं गतं दारिद्र्यमेव च आगता सुखसम्पत्ति पुण्योऽहं तव दर्शना। बैठ जाएं, अपने अपने आसन के ऊपर आ जाएं। क्षमा प्रार्थना मांगे भगवती से। हे भगवती माँ।